श्रीगणेशाय नमः। ॐ श्रीपञ्चवदनाय आञ्जनेयाय नमः। ॐ अस्य श्री पञ्चमुख हनुमन्मन्त्रस्य ब्रह्मा ऋषिः गायत्री छन्दः पञ्चमुख विराट हनुमान् देवतारीं बीजं श्रीशक्तिः क्रौङ्कीलकं क्रूकवचं क्रय अस्त्राय फट् इति दिग्बन्धः। श्रीगरुडुवाच अथ ध्यानं प्रवक्ष्यामि शृणु सर्वाङ्गसुन्दरी। यत्कृतं देवदेवेन ध्यानं हनुमतः प्रियम्। पंचवक्त्रं महाभीमं त्रिपञ्चनयनैर्युतं बाहुभिर्दशभिर्युक्तं सर्वकामार्थसिद्धिदम्। पूर्वं तु वानरं वक्त्रं कोटिसूर्यसमं प्रभं दंष्ट्राकरालवदनं भ्रुकुटीकुटिलेक्षणम्। अस्यैव दक्षिणं वक्त्रं नारसिंहं महाद्भुतम् अत्युग्रतेजो वपुषं भीषणं भयनाशनम्। पश्चिमं गारुडं वक्त्रं वक्रतुण्डं महाबलं सर्वनागप्रशमनं विषभूतादिकृन्तनम्। उत्तरं सौकरं वक्त्रं कृष्णं दीप्तं नभोपमं पातालसिंहवेतालज्वररोगादिकृन्तनम्। ऊर्ध्वं हयाननं घोरं दानवान्तकरं परं येन वक्त्रेण विप्रेन्द्रतारकाख्यं महासुरम्। जगान शरणं तत्स्यात् सर्वशत्रुहरं परम् ध्यात्वा पञ्चमुखं रुद्रं हनुमन्तं दयानिधिम्। खड्गं त्रिशूलं खट्वाङ्गं पाशमङ्कुशपर्हतं मुष्टिं कौमोदकीं वृक्षं धारयन्तं कमण्डलुम्। भिन्दिपालं ज्ञानमुद्रां दशभिर्मुनिपुङ्गम् एतान्यायुधजालानि धारयन्तं भजाम्यहम्। प्रेतासनोपविष्टं तं सर्वाभरणभूषितं दिव्यमाल्याम्बरधरं दिव्यगन्धानुलेपनं सर्वाश्चर्यमयं देहं हनुमद्विश्वतो मुखम्। पञ्चाशमच्युतमनेकतिचित्रवर्णवक्त्रं शशाङ्कशिखरं कपिराजवर्यम पीताम्बरादिमुकुटे रूपशोभिताङ्गम्। लिङ्गाक्षमाद्यमनिशं मनसा स्मरामि मर्कटेशं महोत्साहं सर्वशत्रुहरं परम्। शत्रुसंहरमारक्ष श्रीमन्नापदमुद्धर। ॐ हरिमर्कटं मर्कटमन्त्रमिदं परिलिख्यति वामतले। यदि नश्यति नश्यति शत्रुकुलम् यदि मुञ्चति वामलता। इदं कवचं पठित्वा तु महाकवचं पठेन्नरः एकवारं जपेत् स्तोत्रं सर्वशत्रुनिवारम्। द्विवारं तु पठेन्नित्यं पुत्रपौत्रप्रवर्धनम्। त्रिवारं च पठेन्नित्यं सर्वसम्पत्करं शुभम्। चतुर्वारं पठेन्नित्यं सर्वरोगनिवारणम्। पञ्चवारं पठेन्नित्यं सर्वलोकवशङ्करम्। षड्वारं च पठेन्नित्यं सर्वदेववशङ्करम्। सप्तवारं पठेन्नित्यं सर्वसौभाग्यकायधनम्। अष्टवारं पठेन्नित्यमिष्टकामाकसिद्धिदम्। द्विवारं पठेन्नित्यं वाजपूकवप्लुयात्। दशवारं पठेन्नित्यं धयनौक्यद्यावलदर्शनम्।
वदामि किं पठेन् नित्यं सर्वसिद्धिर्भवेद्रोहम् युज्यश्च महाव्याख्यायति ऋतुः मोचस्मरणेने महागलो वाग्मयो इति श्रीसूतर्षदसंहितायां श्रीरामचन्द्रसीताम्बोतं पञ्चमुखहनुमन्कवचं सम्पूर्णम्।